ओम श्री गणेशाय नमः। अथ श्री बद्रीनारायण स्तोत्रम्। यो नारायण आत्मरूप इति यज्जानाम्यहं तत्त्वतः, यस्मिन् सर्वमिदं प्रकल्पितमहो रज्ज्वां यथा हिरवृथा। मायाया विनिवर्तकं निजमहो ब्रह्मेति यः श्रूयते। नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहं। ब्रह्मैक्यं निजपावनं सुरुचिरं मायाविहीनं परं। ज्ञात्वा सर्वमतीत्यमायकमिदं जीवेशवेश्वादिकं। यस्मिन्नित्यमहं जले जलमिव प्राप्येकतां संस्थितः। नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम्। एकस्मिन् कथमीदृशं जगदिदं मायापि वा भाव्यते। नैकस्मिन्नितरस्य भाव इति यत् सत्यं श्रुतेः सम्मतं। द्वैतं हेतुरहो भयस्य गदितं ज्ञात्वैक्यमालम्ब्य च। नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम्। वन्द्यापुत्रजनिर्यथैव किल तद् धेतुस्तथैवामृषा। विश्वं तस्य च कारणं तदपि चेन्मिथ्येन्द्रजालादिवत्। यस्मिन्नेव जगन्न हेतुरपि या मायास्य वा प्रस्फुरेत्। नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम्। भ्रान्त्युत्थं यदि वा भवेद्भवतु तज्जीवेशवेश्वादिकं। मायामात्रमिदं न मेऽस्ति नितरां भ्रान्तेरधिष्ठानतः। यस्मिन् भूम्नि नरश्च यो विदिति वा नामापि न श्रूयते। नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम्। जीवनमुक्तिप्रदं शुद्धं श्रीनारायणपञ्चकं। पठनाश्रवणादस्य जीवनमुक्तिमवाप्नुयात्। यो नारायण आत्मरूप इति यज्जानाम्यहं तत्त्वतः, यस्मिन् सर्वमिदं प्रकल्पितमहो रज्ज्वां यथा हिरवृथा। मायाया विनिवर्तकं निजमहो ब्रह्मेति यः श्रूयते। नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम्। ब्रह्मैक्यं निजपावनं सुरुचिरं मायाविहीनं परं। ज्ञात्वा सर्वमतीत्यमायकमिदं जीवेशवेश्वादिकं। यस्मिन्नित्यमहं जले जलमिव प्राप्येकतां संस्थितः। नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम्। एकस्मिन् कथमीदृशं जगदिदं मायापि वा भाव्यते। नैकस्मिन्नितरस्य भाव इति यत् सत्यं श्रुतेः सम्मतं। द्वैतं हेतुरहो भयस्य गदितं ज्ञात्वैक्यमालम्ब्य च। नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम्। वन्द्यापुत्रजनिर्यथैव किल तद् धेतुस्तथैवामृषा। विश्वं तस्य च कारणं तदपि चेन्मिथ्येन्द्रजालादिवत्। यस्मिन्नेव जगन्न हेतुरपि या मायास्य वा प्रस्फुरेत्। नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम्। भ्रान्त्युत्थं यदि वा भवेद्भवतु तज्जीवेशवेश्वादिकं। मायामात्रमिदं न मेऽस्ति नितरां भ्रान्तेरधिष्ठानतः। यस्मिन् भूम्नि नरश्च यो विदिति वा नामापि न श्रूयते।
नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम् जीवनमुक्तिप्रदं शुद्धं श्रीनारायणपञ्चकं पठनाश्रवणादस्य जीवनमुक्तिमवाप्नुयात्। यो नारायण आत्मरूप इति यज्जानाम्यहं तत्त्वतः यस्मिन् सर्वमिदं प्रकल्पितमहो रज्ज्वां यथा हिरवृथा मायाया विनिवर्तकं निजमहो ब्रह्मेति यः श्रूयते नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम् ब्रह्मैक्यं निजपावनं सुरुचिरं मायाविहीनं परं ज्ञात्वा सर्वमतीत्यमायकमिदं जीवेशवेश्वादिकं यस्मिन्नित्यमहं जले जलमिव प्राप्येकतां संस्थितः नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम् एकस्मिन् कथमीदृशं जगदिदं मायापि वा भाव्यते नैकस्मिन्नितरस्य भाव इति यत् सत्यं श्रुतेः सम्मतं द्वैतं हेतुरहो भयस्य गदितं ज्ञात्वैक्यमालम्ब्य च नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम् वन्द्यापुत्रजनिर्यथैव किल तद् धेतुस्तथैवामृषा विश्वं तस्य च कारणं तदपि चेन्मिथ्येन्द्रजालादिवत् यस्मिन्नेव जगन्न हेतुरपि या मायास्य वा प्रस्फुरेत् नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम् भ्रान्त्युत्थं यदि वा भवेद्भवतु तज्जीवेशवेश्वादिकं मायामात्रमिदं न मेऽस्ति नितरां भ्रान्तेरधिष्ठानतः यस्मिन् भूम्नि नरश्च यो विदिति वा नामापि न श्रूयते नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम् जीवनमुक्तिप्रदं शुद्धं श्रीनारायणपञ्चकं पठनाश्रवणादस्य जीवनमुक्तिमवाप्नुयात्। यो नारायण आत्मरूप इति यज्जानाम्यहं तत्त्वतः यस्मिन् सर्वमिदं प्रकल्पितमहो रज्ज्वां यथा हिरवृथा मायाया विनिवर्तकं निजमहो ब्रह्मेति यः श्रूयते नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम् ब्रह्मैक्यं निजपावनं सुरुचिरं मायाविहीनं परं ज्ञात्वा सर्वमतीत्यमायकमिदं जीवेशवेश्वादिकं यस्मिन्नित्यमहं जले जलमिव प्राप्येकतां संस्थितः नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम् एकस्मिन् कथमीदृशं जगदिदं मायापि वा भाव्यते नैकस्मिन्नितरस्य भाव इति यत् सत्यं श्रुतेः सम्मतं द्वैतं हेतुरहो भयस्य गदितं ज्ञात्वैक्यमालम्ब्य च नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम् वन्द्यापुत्रजनिर्यथैव किल तद् धेतुस्तथैवामृषा विश्वं तस्य च कारणं तदपि चेन्मिथ्येन्द्रजालादिवत् यस्मिन्नेव जगन्न हेतुरपि या मायास्य वा प्रस्फुरेत् नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम् भ्रान्त्युत्थं यदि वा भवेद्भवतु तज्जीवेशवेश्वादिकं मायामात्रमिदं न मेऽस्ति नितरां
भ्रान्तेरधिष्ठानतः यस्मिन् भूम्नि नरश्च यो विदिति वा नामापि न श्रूयते नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहं जीवनमुक्तिप्रदं शुद्धं श्रीनारायणपञ्चकं पठनाश्रवणादस्य जीवनमुक्तिमवाप्नुयात्। यो नारायण आत्मरूप इति यज्जानाम्यहं तत्त्वतः यस्मिन् सर्वमिदं प्रकल्पितमहो रज्ज्वां यथा हिरवृथा मायाया विनिवर्तकं निजमहो ब्रह्मेति यः श्रूयते नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहं ब्रह्मैक्यं निजपावनं सुरुचिरं मायाविहीनं परं ज्ञात्वा सर्वमतीत्यमायकमिदं जीवेशवेश्वादिकं यस्मिन्नित्यमहं जले जलमिव प्राप्येकतां संस्थितः नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम्। एकस्मिन् कथमीदृशं जगदिदं मायापि वा भाव्यते नैकस्मिन्नितरस्य भाव इति यत् सत्यं श्रुतेः सम्मतं द्वैतं हेतुरहो भयस्य गदितं ज्ञात्वैक्यमालम्ब्य च नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहं वन्द्यापुत्रजनिर्यथैव किल तद् धेतुस्तथैवामृषा विश्वं तस्य च कारणं तदपि चेन्मिथ्येन्द्रजालादिवत् यस्मिन्नेव जगन्न हेतुरपि या मायास्य वा प्रस्फुरेत् नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहं भ्रान्त्युत्थं यदि वा भवेद् भवतु तज्जीवेशवेश्वादिकं मायामात्रमिदं न मेस्ति नितरां भ्रान्तेरधिष्ठानतः यस्मिन् भूम्नि नरश्च यो विदिति वा नामापि न श्रूयते नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहं जीवनमुक्तिप्रदं शुद्धं श्रीनारायणपञ्चकं पठनाश्रवणादस्य जीवनमुक्तिमवाप्नुयात्। यो नारायण आत्मरूप इति यज्जानाम्यहं तत्त्वतः यस्मिन् सर्वमिदं प्रकल्पितमहो रज्ज्वां यथा हिरवृथा मायाया विनिवर्तकं निजमहो ब्रह्मेति यः श्रूयते नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहं ब्रह्मैक्यं निजपावनं सुरुचिरं मायाविहीनं परं ज्ञात्वा सर्वमतीत्यमायकमिदं जीवेशवेश्वादिकं यस्मिन्नित्यमहं जले जलमिव प्राप्येकतां संस्थितः नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम्। एकस्मिन् कथमीदृशं जगदिदं मायापि वा भाव्यते नैकस्मिन्नितरस्य भाव इति यत् सत्यं श्रुतेः सम्मतं द्वैतं हेतुरहो भयस्य गदितं ज्ञात्वैक्यमालम्ब्य च नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहं वन्द्यापुत्रजनिर्यथैव किल तद् धेतुस्तथैवामृषा विश्वं तस्य च कारणं तदपि चेन्मिथ्येन्द्रजालादिवत् यस्मिन्नेव जगन्न हेतुरपि या मायास्य वा प्रस्फुरेत् नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहं
भ्रान्त्युत्थं यदि वा भवेद् भवतु तज्जीवेशवेश्वादिकं मायामात्रमिदं न मेऽस्ति नितरां भ्रान्तेरधिष्ठानतः यस्मिन् भूम्नि नरश्च यो विदिति वा नामापि न श्रूयते नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहं जीवनमुक्तिप्रदं शुद्धं श्रीनारायणपञ्चकं पठनाश्रवणादस्य जीवनमुक्तिमवाप्नुयात्। यो नारायण आत्मरूप इति यज्जानाम्यहं तत्त्वतः यस्मिन् सर्वमिदं प्रकल्पितमहो रज्ज्वां यथा हिरवृथा मायाया विनिवर्तकं निजमहो ब्रह्मेति यः श्रूयते नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहं ब्रह्मैक्यं निजपावनं सुरुचिरं मायाविहीनं परं ज्ञात्वा सर्वमतीत्यमायकमिदं जीवेशवेश्वादिकं यस्मिन्नित्यमहं जले जलमिव प्राप्येकतां संस्थितः नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम्। एकस्मिन् कथमीदृशं जगदिदं मायापि वा भाव्यते नैकस्मिन्नितरस्य भाव इति यत् सत्यं श्रुतेः सम्मतं द्वैतं हेतुरहो भयस्य गदितं ज्ञात्वैक्यमालम्ब्य च नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम्। वन्द्यापुत्रजनिर्यथैव किल तद् धेतुस्तथैवामृषा विश्वं तस्य च कारणं तदपि चेन्मिथ्येन्द्रजालादिवत् यस्मिन्नेव जगन्न हेतुरपि या मायास्य वा प्रस्फुरेत् नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहं। भ्रान्त्युत्थं यदि वा भवेद् भवतु तज्जीवेशवेश्वादिकं मायामात्रमिदं न मेऽस्ति नितरां भ्रान्तेरधिष्ठानतः यस्मिन् भूम्नि नरश्च यो विदिति वा नामापि न श्रूयते नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहं जीवनमुक्तिप्रदं शुद्धं श्रीनारायणपञ्चकं पठनाश्रवणादस्य जीवनमुक्तिमवाप्नुयात्। यो नारायण आत्मरूप इति यज्जानाम्यहं तत्त्वतः यस्मिन् सर्वमिदं प्रकल्पितमहो रज्ज्वां यथा हिरवृथा मायाया विनिवर्तकं निजमहो ब्रह्मेति यः श्रूयते नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहं ब्रह्मैक्यं निजपावनं सुरुचिरं मायाविहीनं परं ज्ञात्वा सर्वमतीत्यमायकमिदं जीवेशवेश्वादिकं यस्मिन्नित्यमहं जले जलमिव प्राप्येकतां संस्थितः नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम्। एकस्मिन् कथमीदृशं जगदिदं मायापि वा भाव्यते नैकस्मिन्नितरस्य भाव इति यत् सत्यं श्रुतेः सम्मतं द्वैतं हेतुरहो भयस्य गदितं ज्ञात्वैक्यमालम्ब्य च नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम्। वन्द्यापुत्रजनिर्यथैव किल तद् धेतुस्तथैवामृषा विश्वं तस्य च कारणं तदपि चेन्मिथ्येन्द्रजालादिवत् यस्मिन्नेव जगन्न हेतुरपि या
मायास्य वा प्रस्फुरेत् नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम् भ्रान्त्युत्थं यदि वा भवेद् भवतु तज्जीवेशवेश्वादिकं मायामात्रमिदं न मेऽस्ति नितरां भ्रान्तेरधिष्ठानतः यस्मिन् भूम्नि नरश्च यो विदिति वा नामापि न श्रूयते नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम् जीवनमुक्तिप्रदं शुद्धं श्रीनारायणपञ्चकं पठनाश्रवणादस्य जीवनमुक्तिमवाप्नुयात्। यो नारायण आत्मरूप इति यज्जानाम्यहं तत्त्वतः यस्मिन् सर्वमिदं प्रकल्पितमहो रज्ज्वां यथा हिरवृथा मायाया विनिवर्तकं निजमहो ब्रह्मेति यः श्रूयते नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम् ब्रह्मैक्यं निजपावनं सुरुचिरं मायाविहीनं परं ज्ञात्वा सर्वमतीत्यमायकमिदं जीवेशवेश्वादिकं यस्मिन्नित्यमहं जले जलमिव प्राप्येकतां संस्थितः नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम् एकस्मिन् कथमीदृशं जगदिदं मायापि वा भाव्यते नैकस्मिन्नितरस्य भाव इति यत् सत्यं श्रुतेः सम्मतम् द्वैतं हेतुरहो भयस्य गदितं ज्ञात्वैक्यमालम्ब्य च नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम् वन्द्यापुत्रजनिर्यथैव किल तद् धेतुस्तथैवामृषा विश्वं तस्य च कारणं तदपि चेन्मिथ्येन्द्रजालादिवत् यस्मिन्नेव जगन्न हेतुरपि या मायास्य वा प्रस्फुरेत् नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम् भ्रान्त्युत्थं यदि वा भवेद् भवतु तज्जीवेशवेश्वादिकं मायामात्रमिदं न मेऽस्ति नितरां भ्रान्तेरधिष्ठानतः यस्मिन् भूम्नि नरश्च यो विदिति वा नामापि न श्रूयते नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम् जीवनमुक्तिप्रदं शुद्धं श्रीनारायणपञ्चकं पठनाश्रवणादस्य जीवनमुक्तिमवाप्नुयात्। यो नारायण आत्मरूप इति यज्जानाम्यहं तत्त्वतः यस्मिन् सर्वमिदं प्रकल्पितमहो रज्ज्वां यथा हिरवृथा मायाया विनिवर्तकं निजमहो ब्रह्मेति यः श्रूयते नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम् ब्रह्मैक्यं निजपावनं सुरुचिरं मायाविहीनं परं ज्ञात्वा सर्वमतीत्यमायकमिदं जीवेशवेश्वादिकं यस्मिन्नित्यमहं जले जलमिव प्राप्येकतां संस्थितः नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम् एकस्मिन् कथमीदृशं जगदिदं मायापि वा भाव्यते नैकस्मिन्नितरस्य भाव इति यत् सत्यं श्रुतेः सम्मतम् द्वैतं हेतुरहो भयस्य गदितं ज्ञात्वैक्यमालम्ब्य च नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम् वन्द्यापुत्रजनिर्यथैव किल तद् धेतुस्तथैवामृषा
विश्वं तस्य च कारणं तदपि चेन्मिथ्येन्द्रजालादिवत् यस्मिन्नेव जगन्न हेतुरपि या मायास्य वा प्रस्फुरेत् नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम् भ्रान्त्युत्थं यदि वा भवेद्भवतु तज्जीवेशवेश्वादिकं मायामात्रमिदं न मेऽस्ति नितरां भ्रान्तेरधिष्ठानतः यस्मिन् भूम्नि नरश्च यो विदिति वा नामापि न श्रूयते नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम् जीवनमुक्तिप्रदं शुद्धं श्रीनारायणपञ्चकं पठनाश्रवणादस्य जीवनमुक्तिमवाप्नुयात् यो नारायण आत्मरूप इति यज्जानाम्यहं तत्त्वतः यस्मिन् सर्वमिदं प्रकल्पितमहो रज्ज्वां यथा हिरवृथा मायाया विनिवर्तकं निजमहो ब्रह्मेति यः श्रूयते नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम् ब्रह्मैक्यं निजपावनं सुरुचिरं मायाविहीनं परं ज्ञात्वा सर्वमतीत्यमायिकमिदं जीवेशवेश्वादिकं यस्मिन्नित्यमहं जले जलमिव प्राप्येकतां संस्थितः नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम् एकस्मिन् कथमीदृशं जगदिदं मायापि वा भाव्यते नैकस्मिन्नितरस्य भाव इति यत् सत्यं श्रुतेः सम्मतम् द्वैतं हेतुरहो भयस्य गदितं ज्ञात्वैक्यमालम्ब्य च नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम् वन्द्यापुत्रजनिर्यथैव किल तद् धेतुस्तथैवामृषा विश्वं तस्य च कारणं तदपि चेन्मिथ्येन्द्रजालादिवत् यस्मिन्नेव जगन्न हेतुरपि या मायास्य वा प्रस्फुरेत् नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम् भ्रान्त्युत्थं यदि वा भवेद्भवतु तज्जीवेशवेश्वादिकं मायामात्रमिदं न मेऽस्ति नितरां भ्रान्तेरधिष्ठानतः यस्मिन् भूम्नि नरश्च यो विदिति वा नामापि न श्रूयते नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम् जीवनमुक्तिप्रदं शुद्धं श्रीनारायणपञ्चकं पठनाश्रवणादस्य जीवनमुक्तिमवाप्नुयात् यो नारायण आत्मरूप इति यज्जानाम्यहं तत्त्वतः यस्मिन् सर्वमिदं प्रकल्पितमहो रज्ज्वां यथा हिरवृथा मायाया विनिवर्तकं निजमहो ब्रह्मेति यः श्रूयते नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम् ब्रह्मैक्यं निजपावनं सुरुचिरं मायाविहीनं परं ज्ञात्वा सर्वमतीत्यमायिकमिदं जीवेशवेश्वादिकं यस्मिन्नित्यमहं जले जलमिव प्राप्येकतां संस्थितः नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम् एकस्मिन् कथमीदृशं जगदिदं मायापि वा भाव्यते नैकस्मिन्नितरस्य भाव इति यत् सत्यं श्रुतेः सम्मतम् द्वैतं हेतुरहो भयस्य गदितं ज्ञात्वैक्यमालम्ब्य च नित्यं तं बदरीश्वरं गुरुवरं
सच्चित्सुखं नौम्यहं। वन्द्यापुत्रजनिर्यथैव किल तद् धेतुस्तथैवामृषा। विश्वं तस्य च कारणं तदपि चेन्मिथ्येन्द्रजालादिवत्। यस्मिन्नेव जगन्न हेतुरपि या मायास्य वा प्रस्फुरेत्। नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम्। भ्रान्त्युत्थं यदि वा भवेद्भवतु तज्जीवेशवेश्वादिकं। मायामात्रमिदं न मेऽस्ति नितरां भ्रान्तेरधिष्ठानतः। यस्मिन् भूम्नि नरश्च यो विदिति वा नामापि न श्रूयते। नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम्। जीवनमुक्तिप्रदं शुद्धं श्रीनारायणपञ्चकं। पठनाश्रवणादस्य जीवनमुक्तिमवाप्नुयात्। यो नारायण आत्मरूप इति यज्जानाम्यहं तत्त्वतः। यस्मिन् सर्वमिदं प्रकल्पितमहो रज्ज्वां यथा हिरवृथा। मायाया विनिवर्तकं निजमहो ब्रह्मेति यः श्रूयते। नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम्। ब्रह्मैक्यं निजपावनं सुरुचिरं मायाविहीनं परं। ज्ञात्वा सर्वमतीत्यमायकमिदं जीवेशवेश्वादिकं। यस्मिन्नित्यमहं जले जलमिव प्राप्येकतां संस्थितः। नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम्। एकस्मिन् कथमीदृशं जगदिदं मायापि वा भाव्यते। नैकस्मिन्नितरस्य भाव इति यत् सत्यं श्रुतेः सम्मतं। द्वैतं हेतुरहो भयस्य गदितं ज्ञात्वैक्यमालम्ब्य च। नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम्। वन्द्यापुत्रजनिर्यथैव किल तद् धेतुस्तथैवामृषा। विश्वं तस्य च कारणं तदपि चेन्मिथ्येन्द्रजालादिवत्। यस्मिन्नेव जगन्न हेतुरपि या मायास्य वा प्रस्फुरेत्। नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम्। भ्रान्त्युत्थं यदि वा भवेद्भवतु तज्जीवेशवेश्वादिकं। मायामात्रमिदं न मेऽस्ति नितरां भ्रान्तेरधिष्ठानतः। यस्मिन् भूम्नि नरश्च यो विदिति वा नामापि न श्रूयते। नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम्। जीवनमुक्तिप्रदं शुद्धं श्रीनारायणपञ्चकं। पठनाश्रवणादस्य जीवनमुक्तिमवाप्नुयात्। यो नारायण आत्मरूप इति यज्जानाम्यहं तत्त्वतः। यस्मिन् सर्वमिदं प्रकल्पितमहो रज्ज्वां यथा हिरवृथा। मायाया विनिवर्तकं निजमहो ब्रह्मेति यः श्रूयते। नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम्। ब्रह्मैक्यं निजपावनं सुरुचिरं मायाविहीनं परं। ज्ञात्वा सर्वमतीत्यमायकमिदं जीवेशवेश्वादिकं। यस्मिन्नित्यमहं जले जलमिव प्राप्येकतां संस्थितः। नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम्। एकस्मिन् कथमीदृशं जगदिदं मायापि वा भाव्यते। नैकस्मिन्नितरस्य भाव इति यत् सत्यं श्रुतेः सम्मतं।
द्वैतं हेतुरहो भयस्य गदितं ज्ञात्वैक्यमालम्ब्य च नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहं वन्द्यापुत्रजनिर्यथैव किल तद् धेतुस्तथैवामृषा विश्वं तस्य च कारणं तदपि चेन्मिथ्येन्द्रजालादिवत् यस्मिन्नेव जगन्न हेतुरपि या मायास्य वा प्रस्फुरेत् नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहं भ्रान्त्युत्थं यदि वा भवेद्भवतु तज्जीवेशवेश्वादिकं मायामात्रमिदं न मेऽस्ति नितरां भ्रान्तेरधिष्ठानतः यस्मिन् भूम्नि नरश्च यो विदिति वा नामापि न श्रूयते नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहं जीवनमुक्तिप्रदं शुद्धं श्रीनारायणपञ्चकं पठनाश्रवणादस्य जीवनमुक्तिमवाप्नुयात् यो नारायण आत्मरूप इति यज्जानाम्यहं तत्त्वतः यस्मिन् सर्वमिदं प्रकल्पितमहो रज्ज्वां यथा हिरवृथा मायाया विनिवर्तकं निजमहो ब्रह्मेति यः श्रूयते नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहं ब्रह्मैक्यं निजपावनं सुरुचिरं मायाविहीनं परं ज्ञात्वा सर्वमतीत्यमायकमिदं जीवेशवेश्वादिकं यस्मिन्नित्यमहं जले जलमिव प्राप्येकतां संस्थितः नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम् एकस्मिन् कथमीदृशं जगदिदं मायापि वा भाव्यते नैकस्मिन्नितरस्य भाव इति यत् सत्यं श्रुतेः सम्मतं द्वैतं हेतुरहो भयस्य गदितं ज्ञात्वैक्यमालम्ब्य च नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहं वन्द्यापुत्रजनिर्यथैव किल तद् धेतुस्तथैवामृषा विश्वं तस्य च कारणं तदपि चेन्मिथ्येन्द्रजालादिवत् यस्मिन्नेव जगन्न हेतुरपि या मायास्य वा प्रस्फुरेत् नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहं भ्रान्त्युत्थं यदि वा भवेद्भवतु तज्जीवेशवेश्वादिकं मायामात्रमिदं न मेऽस्ति नितरां भ्रान्तेरधिष्ठानतः यस्मिन् भूम्नि नरश्च यो विदिति वा नामापि न श्रूयते नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहं जीवनमुक्तिप्रदं शुद्धं श्रीनारायणपञ्चकं पठनाश्रवणादस्य जीवनमुक्तिमवाप्नुयात् यो नारायण आत्मरूप इति यज्जानाम्यहं तत्त्वतः यस्मिन् सर्वमिदं प्रकल्पितमहो रज्ज्वां यथा हिरवृथा मायाया विनिवर्तकं निजमहो ब्रह्मेति यः श्रूयते नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहं ब्रह्मैक्यं निजपावनं सुरुचिरं मायाविहीनं परं ज्ञात्वा सर्वमतीत्यमायकमिदं जीवेशवेश्वादिकं यस्मिन्नित्यमहं जले जलमिव प्राप्येकतां संस्थितः नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम् एकस्मिन् कथमीदृशं जगदिदं
मायापि वा भाव्यते नैकस्मिन्नितरस्य भाव इति यत् सत्यं श्रुतेः सम्मतं द्वैतं हेतुरहो भयस्य गदितं ज्ञात्वैक्यमालम्ब्य च नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहं वन्द्यापुत्रजनिर्यथैव किल तद् धेतुस्तथैवामृषा विश्वं तस्य च कारणं तदपि चेन्मिथ्येन्द्रजालादिवत् यस्मिन्नेव जगन्न हेतुरपि या मायास्य वा प्रस्फुरेत् नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहं भ्रान्त्युत्थं यदि वा भवेद् भवतु तज्जीवेशवेश्वादिकं मायामात्रमिदं न मेऽस्ति नितरां भ्रान्तेरधिष्ठानतः यस्मिन् भूम्नि नरश्च यो विदिति वा नामापि न श्रूयते नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहं जीवनमुक्तिप्रदं शुद्धं श्रीनारायणपञ्चकं पठनाश्रवणादस्य जीवनमुक्तिमवाप्नुयात् यो नारायण आत्मरूप इति यज्जानाम्यहं तत्त्वतः यस्मिन् सर्वमिदं प्रकल्पितमहो रज्ज्वां यथा हिरवृथा मायाया विनिवर्तकं निजमहो ब्रह्मेति यः श्रूयते नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहं ब्रह्मैक्यं निजपावनं सुरुचिरं मायाविहीनं परं ज्ञात्वा सर्वमतीत्यमायकमिदं जीवेशवेश्वादिकं यस्मिन्नित्यमहं जले जलमिव प्राप्येकतां संस्थितः नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम् एकस्मिन् कथमीदृशं जगदिदं मायापि वा भाव्यते नैकस्मिन्नितरस्य भाव इति यत् सत्यं श्रुतेः सम्मतं द्वैतं हेतुरहो भयस्य गदितं ज्ञात्वैक्यमालम्ब्य च नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहं वन्द्यापुत्रजनिर्यथैव किल तद् धेतुस्तथैवामृषा विश्वं तस्य च कारणं तदपि चेन्मिथ्येन्द्रजालादिवत् यस्मिन्नेव जगन्न हेतुरपि या मायास्य वा प्रस्फुरेत् नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहं भ्रान्त्युत्थं यदि वा भवेद् भवतु तज्जीवेशवेश्वादिकं मायामात्रमिदं न मेऽस्ति नितरां भ्रान्तेरधिष्ठानतः यस्मिन् भूम्नि नरश्च यो विदिति वा नामापि न श्रूयते नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहं जीवनमुक्तिप्रदं शुद्धं श्रीनारायणपञ्चकं पठनाश्रवणादस्य जीवनमुक्तिमवाप्नुयात् यो नारायण आत्मरूप इति यज्जानाम्यहं तत्त्वतः यस्मिन् सर्वमिदं प्रकल्पितमहो रज्ज्वां यथा हिरवृथा मायाया विनिवर्तकं निजमहो ब्रह्मेति यः श्रूयते नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहं ब्रह्मैक्यं निजपावनं सुरुचिरं मायाविहीनं परं ज्ञात्वा सर्वमतीत्यमायकमिदं जीवेशवेश्वादिकं यस्मिन्नित्यमहं जले जलमिव प्राप्येकतां संस्थितः
नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम्। एकस्मिन् कथमीदृशं जगदिदं मायापि वा भाव्यते, नैकस्मिन्नितरस्य भाव इति यत् सत्यं श्रुतेः सम्मतं। द्वैतं हेतुरहो भयस्य गदितं ज्ञात्वैक्यमालम्ब्य च, नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम्। वन्द्यापुत्रजनिर्यथैव किल तद् धेतुस्तथैवामृषा, विश्वं तस्य च कारणं तदपि चेन्मिथ्येन्द्रजालादिवत्। यस्मिन्नेव जगन्न हेतुरपि या मायास्य वा प्रस्फुरेत्, नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम्। भ्रान्त्युत्थं यदि वा भवेद् भवतु तज्जीवेशवेश्वादिकं, मायामात्रमिदं न मेऽस्ति नितरां भ्रान्तेरधिष्ठानतः। यस्मिन् भूम्नि नरश्च यो विदिति वा नामापि न श्रूयते, नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम्। जीवनमुक्तिप्रदं शुद्धं श्रीनारायणपञ्चकं, पठनाश्रवणादस्य जीवनमुक्तिमवाप्नुयात्। यो नारायण आत्मरूप इति यज्जानाम्यहं तत्त्वतः, यस्मिन् सर्वमिदं प्रकल्पितमहो रज्ज्वां यथा हिरवृथा। मायाया विनिवर्तकं निजमहो ब्रह्मेति यः श्रूयते, नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम्। ब्रह्मैक्यं निजपावनं सुरुचिरं मायाविहीनं परं, ज्ञात्वा सर्वमतीत्यमायकमिदं जीवेशवेश्वादिकं। यस्मिन्नित्यमहं जले जलमिव प्राप्येकतां संस्थितः, नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम्। एकस्मिन् कथमीदृशं जगदिदं मायापि वा भाव्यते, नैकस्मिन्नितरस्य भाव इति यत् सत्यं श्रुतेः सम्मतं। द्वैतं हेतुरहो भयस्य गदितं ज्ञात्वैक्यमालम्ब्य च, नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम्। वन्द्यापुत्रजनिर्यथैव किल तद् धेतुस्तथैवामृषा, विश्वं तस्य च कारणं तदपि चेन्मिथ्येन्द्रजालादिवत्। यस्मिन्नेव जगन्न हेतुरपि या मायास्य वा प्रस्फुरेत्, नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम्। भ्रान्त्युत्थं यदि वा भवेद् भवतु तज्जीवेशवेश्वादिकं, मायामात्रमिदं न मेऽस्ति नितरां भ्रान्तेरधिष्ठानतः। यस्मिन् भूम्नि नरश्च यो विदिति वा नामापि न श्रूयते, नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम्। जीवनमुक्तिप्रदं शुद्धं श्रीनारायणपञ्चकं, पठनाश्रवणादस्य जीवनमुक्तिमवाप्नुयात्। यो नारायण आत्मरूप इति यज्जानाम्यहं तत्त्वतः, यस्मिन् सर्वमिदं प्रकल्पितमहो रज्ज्वां यथा हिरवृथा। मायाया विनिवर्तकं निजमहो ब्रह्मेति यः श्रूयते, नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम्। ब्रह्मैक्यं निजपावनं सुरुचिरं मायाविहीनं परं, ज्ञात्वा सर्वमतीत्यमायकमिदं
जीवेशवेश्वादिकं यस्मिन्नित्यमहं जले जलमिव प्राप्येकतां संस्थितः नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम्। एकस्मिन् कथमीदृशं जगदिदं मायापि वा भाव्यते नैकस्मिन्नितरस्य भाव इति यत् सत्यं श्रुतेः सम्मतं। द्वैतं हेतुरहो भयस्य गदितं ज्ञात्वैक्यमालम्ब्य च नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम्। वन्द्यापुत्रजनिर्यथैव किल तद् धेतुस्तथैवामृषा विश्वं तस्य च कारणं तदपि चेन्मिथ्येन्द्रजालादिवत् यस्मिन्नेव जगन्न हेतुरपि या मायास्य वा प्रस्फुरेत् नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम्। भ्रान्त्युत्थं यदि वा भवेद् भवतु तज्जीवेशवेश्वादिकं मायामात्रमिदं न मेस्ति नितरां भ्रान्तेरधिष्ठानतः यस्मिन् भूम्नि नरश्च यो विदिति वा नामापि न श्रूयते नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम्। जीवनमुक्तिप्रदं शुद्धं श्रीनारायणपञ्चकं पठनाश्रवणादस्य जीवनमुक्तिमवाप्नुयात्। यो नारायण आत्मरूप इति यज्जानाम्यहं तत्त्वतः यस्मिन् सर्वमिदं प्रकल्पितमहो रज्ज्वां यथा हिरवृथा मायाया विनिवर्तकं निजमहो ब्रह्मेति यः श्रूयते नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम्। ब्रह्मैक्यं निजपावनं सुरुचिरं मायाविहीनं परं ज्ञात्वा सर्वमतीत्यमायकमिदं जीवेशवेश्वादिकं यस्मिन्नित्यमहं जले जलमिव प्राप्येकतां संस्थितः नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम्। एकस्मिन् कथमीदृशं जगदिदं मायापि वा भाव्यते नैकस्मिन्नितरस्य भाव इति यत् सत्यं श्रुतेः सम्मतं। द्वैतं हेतुरहो भयस्य गदितं ज्ञात्वैक्यमालम्ब्य च नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम्। वन्द्यापुत्रजनिर्यथैव किल तद् धेतुस्तथैवामृषा विश्वं तस्य च कारणं तदपि चेन्मिथ्येन्द्रजालादिवत् यस्मिन्नेव जगन्न हेतुरपि या मायास्य वा प्रस्फुरेत् नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम्। भ्रान्त्युत्थं यदि वा भवेद् भवतु तज्जीवेशवेश्वादिकं मायामात्रमिदं न मेस्ति नितरां भ्रान्तेरधिष्ठानतः यस्मिन् भूम्नि नरश्च यो विदिति वा नामापि न श्रूयते नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम्। जीवनमुक्तिप्रदं शुद्धं श्रीनारायणपञ्चकं पठनाश्रवणादस्य जीवनमुक्तिमवाप्नुयात्। यो नारायण आत्मरूप इति यज्जानाम्यहं तत्त्वतः यस्मिन् सर्वमिदं प्रकल्पितमहो रज्ज्वां यथा हिरवृथा मायाया विनिवर्तकं निजमहो ब्रह्मेति यः श्रूयते नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम्।
ब्रह्मैक्यं निजपावनं सुरुचिरं मायाविहीनं परं ज्ञात्वा सर्वमतीत्यमायकमिदं जीवेशवेश्वादिकं यस्मिन्नित्यमहं जले जलमिव प्राप्येकतां संस्थितः नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम् एकस्मिन् कथमीदृशं जगदिदं मायापि वा भाव्यते नैकस्मिन्नितरस्य भाव इति यत् सत्यं श्रुतेः सम्मतं द्वैतं हेतुरहो भयस्य गदितं ज्ञात्वैक्यमालम्ब्य च नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम् वन्द्यापुत्रजनिर्यथैव किल तद् धेतुस्तथैवामृषा विश्वं तस्य च कारणं तदपि चेन्मिथ्येन्द्रजालादिवत् यस्मिन्नेव जगन्न हेतुरपि या मायास्य वा प्रस्फुरेत् नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम् भ्रान्त्युत्थं यदि वा भवेद् भवतु तज्जीवेशवेश्वादिकं मायामात्रमिदं न मेऽस्ति नितरां भ्रान्तेरधिष्ठानतः यस्मिन् भूम्नि नरश्च यो विदिति वा नामापि न श्रूयते नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम् जीवनमुक्तिप्रदं शुद्धं श्रीनारायणपञ्चकं पठनाश्रवणादस्य जीवनमुक्तिमवाप्नुयात् यो नारायण आत्मरूप इति यज्जानाम्यहं तत्त्वतः यस्मिन् सर्वमिदं प्रकल्पितमहो रज्ज्वां यथा हिरवृथा मायाया विनिवर्तकं निजमहो ब्रह्मेति यः श्रूयते नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम् ब्रह्मैक्यं निजपावनं सुरुचिरं मायाविहीनं परं ज्ञात्वा सर्वमतीत्यमायकमिदं जीवेशवेश्वादिकं यस्मिन्नित्यमहं जले जलमिव प्राप्येकतां संस्थितः नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम् एकस्मिन् कथमीदृशं जगदिदं मायापि वा भाव्यते नैकस्मिन्नितरस्य भाव इति यत् सत्यं श्रुतेः सम्मतं द्वैतं हेतुरहो भयस्य गदितं ज्ञात्वैक्यमालम्ब्य च नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम् वन्द्यापुत्रजनिर्यथैव किल तद् धेतुस्तथैवामृषा विश्वं तस्य च कारणं तदपि चेन्मिथ्येन्द्रजालादिवत् यस्मिन्नेव जगन्न हेतुरपि या मायास्य वा प्रस्फुरेत् नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम् भ्रान्त्युत्थं यदि वा भवेद् भवतु तज्जीवेशवेश्वादिकं मायामात्रमिदं न मेऽस्ति नितरां भ्रान्तेरधिष्ठानतः यस्मिन् भूम्नि नरश्च यो विदिति वा नामापि न श्रूयते नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम् जीवनमुक्तिप्रदं शुद्धं श्रीनारायणपञ्चकं पठनाश्रवणादस्य जीवनमुक्तिमवाप्नुयात् यो नारायण आत्मरूप इति यज्जानाम्यहं तत्त्वतः यस्मिन् सर्वमिदं प्रकल्पितमहो रज्ज्वां यथा हिरवृथा मायाया विनिवर्तकं निजमहो
ब्रह्मेति यः श्रूयते नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम् ब्रह्मैक्यं निजपावनं सुरुचिरं मायाविहीनं परं ज्ञात्वा सर्वमतीत्यमायकमिदं जीवेशवेश्वादिकं यस्मिन्नित्यमहं जले जलमिव प्राप्येकतां संस्थितः नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम् एकस्मिन् कथमीदृशं जगदिदं मायापि वा भाव्यते नैकस्मिन्नितरस्य भाव इति यत् सत्यं श्रुतेः सम्मतं द्वैतं हेतुरहो भयस्य गदितं ज्ञात्वैक्यमालम्ब्य च नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम् वन्द्यापुत्रजनिर्यथैव किल तद् धेतुस्तथैवामृषा विश्वं तस्य च कारणं तदपि चेन्मिथ्येन्द्रजालादिवत् यस्मिन्नेव जगन्न हेतुरपि या मायास्य वा प्रस्फुरेत् नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम् भ्रान्त्युत्थं यदि वा भवेद्भवतु तज्जीवेशवेश्वादिकं मायामात्रमिदं न मेऽस्ति नितरां भ्रान्तेरधिष्ठानतः यस्मिन् भूम्नि नरश्च यो विदिति वा नामापि न श्रूयते नित्यं तं बदरीश्वरं गुरुवरं सच्चित्सुखं नौम्यहम् जीवनमुक्तिप्रदं शुद्धं श्रीनारायणपञ्चकं पठनाश्रवणादस्य जीवनमुक्तिमवाप्नुयात्।